अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाभयातात् सर्वतो मां पाहि पाहि समन्तात् त्वं माङ्गयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वतिष्ठति सर्वं जगदं त्वयि नैवेश्यते सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नरो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः